ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं साक्रतो दृष्ट्वा युद्धाय समवस्थितम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं साक्रतो दृष्ट्वा युद्धाय समवस्थितं। दैवदैश्य समागम्य द्रष्टुमप्यागतोरणम् उपागम्याब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावगं जपन्नित्यम् अक्षय्यं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकोशेष तेजस्वी रश्मि भावनग एष देवासुरगणान् लोकान् बाधिकवस्थितिः। एक ब्रह्माश्च विष्णुश्च शिवस्कन्दा प्रजापतिः महेन्द्रस्तनदकालो यमः सोमां हिमाम्पतिः। पितरो वसवत्सात्य अश्विनौ मरुदो मनुः वायुर्वह्नि प्रजाप्राण ऋदुगर्ता प्रभाकरग आदित्य सविता सूर्य गगपूषा गभस्तिमान् सुवर्ण सदृशो भानु हिरण्यरेदा दिवाकर। हरिदस्वसहस्राक्षि सप्तसर्वी मरीषिमान् तिमिरोन्मदन शम्भु दष्टमार्ताण्डगोषुमान् हिरण्यगर्भशिशिर दवनो भास्करो रविः अग्निगर्भोदिदे पुत्रो सङ्गच्छिशिरानसनग। व्यामनादस्तमो वेदी ऋक्यजुक्सामवारः कना विष्णुरवामित्रो विञ्जवीरि प्लवङ्गमा आदवी मण्डली मृत्यु पिङ्गलः सर्वस्थावनः गविर्विश्वो महातेजो रक्तः सर्वोद्भवः। ाणाम् अधिभो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वामकिरये भस्मिमात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः। जयाय जयभद्राय हर्षस्वस्याय नमो नमः। नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मसेनाच्युदेशाय सूर्यादित्यवर्षसे पार्श्वदे सर्वभाषाय रौद्राय वपुषे मनग। नमोग्नाय हिमग्नाय शत्रुघ्नाय मिदात्मने हृदनग्नग्नाय देवाय ज्योतिषां पदये नमः। तप्तसामिगराभाय वन्नये विश्वकर्मणे नमोस्तमो विनिघ्नाय ऋषये लोकसाक्षिणे नायत्येषु वैभूतं तदेव सृजिवग वायत्येष दवत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च बलं सैवाग्निहोत्रिणां वेदाशक्रदवैश्वस्य क्रतूनां बलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविप्रभुः। येन मावत्सु पृच्छेषु कान्तारेषु बलेषु गीतयन् पुरुषः कश्चिन् नावसीद राघव पूजयस्वैनमेघाक्रो देवदेवं जगत्पदिम् एकत्रिगुणितं जपत्वा युक्तेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावण त्वं विदिष्यसि एवमुक्त्वा ददगस्त्यो जगामश्च यदागतम् एतच्छ्रुत्वेष महातेज नष्टः शोकभवत्पद तारयम्यशु सुप्रीतो राघवः प्रयत्नात्मवान्। आदित्यं प्रेष्य जपत्वादु परं हर्षमवात्मवान् क्रीडासं यशुशीर्भूत्वा तनुराधाय वीर्यवान् रावणं प्रेष्य हृष्टात्मा युद्धाय समुवाहम सर्वत्यनेन मगधा पदे दश्यादृतोद्भवन्। आदर विदरवन्निरीश्य रामं मुदितमना परमं प्रहृष्यमाण निधि सरवधि संशयं विदित्वा सुरगणमत्यगदो वसत्वरोऽपि।